श्रीरङ्गनाथ पादुकासहस्रं पद्धति 14 नादपद्धतिः अनुष्टुप् श्रुतीनां भूषणानां ते शङ्गे रङ्गेन्द्रपादुके मिथस्सङ्कर्षसञ्जातं रजः किमपि सिञ्चितं वसन्तमालिका मुरभिन्मणिपादुके भवत्या स्तुतिमाकर्णयदां मया निबद्धाम् अवधीरयसीव मञ्जुनादैरचमत्कारवचांसि दुर्जनानां विहितेष्वभिवादनेषु वेदैर्गमनोदीरितगर्भरत्ननादा मधुरं मधुवैरिपादरक्षे भवती प्रत्यभिवादनं विधत्ते स्वददे किमिहैव रङ्गनाथो मयि तिष्ठन् यदि वा पदे परस्मिन् इति पृच्छसि देवि नूनमस्मान् मधुरैस्त्वं मणिपादुके निनादैः अवरोधगदस्य रङ्गभर्तुर्गदिषु व्यञ्चितगर्भरत्ननादा प्रतिसल्लपसीव पादुके त्वं कमलानूपुरमञ्जुषिञ्चितानां मुरभिचरणारविन्दरूपं महितानन्दमवाप्य पूरुषार्थम् अनखैर्मणिपादुके निनादैरहमन्नाद इतीव गायसि त्वं मधुवैरिपदाम्बुजं भजन्ती मणिपादावनि मञ्जुषिञ्जितेन पठसीव मुहुस्वयं प्रजानामपरोपज्ञमरिष्टशान्तिमन्त्रं श्रुतिभिः परमं पदं मुरारेरनिदङ्कारमनेवमित्युपात्तम् इदमिद्धमिति ब्रवीषि नूनं मणिपादावनि मञ्जुभिः प्रणादैः मुनयः प्रणिधानसन्निरुद्धे हृदि रङ्गेश्वररत्नपादुके त्वां विनिवेश्य विभावयन्त्यनन्या प्रणवस्य प्रणिधिं तव प्रणादम् मधुरं मणिपादुके प्रवृत्ते भवती रङ्गे पदेर्विहारकाले अभयार्थनया समभ्युपेदा न विसंवादयतीव मञ्जुनादैः श्लोक 11 शवसोर्मम पारणां दिशन्ति मणिपादावनिमञ्जुलैः प्रणादैः रमया क्षमया च दत्तहस्तं समये रङ्गधुरीणमानयेधाः मञ्जुभाषिणी अनुयादि नित्यममृतात्मिकां कलां तव रङ्गचन्द्रमणिपादुचङ्कृतं श्रवसामुखेन परिभुज्य यत्क्षणा दजरामरत्वमुपयान्ति साधवः परुषैरजस्रमसतामनर्थकैः परिवादपैशुनविकर्धनादिभिः मधुकैडभारिमणिपादुके मम श्रुतिदुष्कृतानि विनिवारयस्वनैः रथोद्धता पादुके परिजनस्य दूरदः सूचयन्ति खलु तावकास्वनाः लीलया भुजगतल्पमुज्झदश्रीमतस्त्रिचतुरान् पदक्रमान् देवि दैत्यदमनाय सत्वरं प्रस्थितस्य मणिपादुके प्रभोः विश्वमङ्गलविशेषसूचकं शाकुनं भवति तावकमृतं दातुमर्हसि तदा मम श्रुतौ देवि रङ्गपदिरत्नपादुके विह्वलस्य भवदीयसिञ्चितं स्वादुकर्णरसनारसायनं पुष्पिताग्र अहमुपरि समस्तदेवतानामुपरि ममैष विभाति वासुदेवः
तदिह परतरं न किञ्चिदस्माद्दिदि वदसीव पदावनिप्रणादैः अवनदविबुधेन्द्रमौलिमाला मधुमदशिक्षितमन्धरप्रयाता प्रथयसि परिरब्धशौरिपादा मणिकलहेन वियादजल्पितानि मन्दाक्रान्ता आस्थानेषु त्रिदशमहितान् वार्तयित्वा विहारान् स्थाने स्थाने निजपरिजनं वारयित्वा यथार्हं वासागारं स्वयमुपसरन् पादुके मञ्चुनादामापर्यङ्गान्न खलु भवतीं रङ्गनाथो जहाति अन्धर्न्यस्तैर्मणिभिरुदितं पादुके रङ्गबन्धौ मन्दं मन्दं निहितचरणे मञ्जुलं ते निनादं पश्यन्त्यादिक्रमपरिणते प्राक्तनीं तां पराया मन्ये मित्रा वरुणविषया दुच्चरन्तीमवस्थाम्। श्लोक 21 प्रख्यातानां परिषदि सदां कारयित्वा प्रतिज्ञां प्रायेण त्वां प्रथितविभवां वर्णयन्ती मया त्वं पादन्यासक्रममनुगुणं प्राप्य रङ्गाधिराजात् पद्यारम्भान् गणयसि परं पादुके स्वैर्निनादैः विष्णोरस्मिन् पदसरसिजे वृत्तिभेदैर्विचित्रैरैदम्बर्यं निगमवचसा मैककण्ठ्येन सिद्धं युद्धं पुंसा मणिपुणधियां पादुके त्वं तदेव स्पृष्ट्वा सत्यं वदसि नियतं मञ्जुना शिञ्चितेन आम्नायैस्त्वा मनितरपरैस्तोदुमभ्युद्यतानां मध्ये भक्र्या मधुविजयिनः पादुके मोहभाजां शिक्षात्तत्त्वस्खलितवचसां शिक्षयस्येव पुंसां मात्रादीनि स्वयमनुपदं मञ्चुभिः स्वैर्निनादैः लक्ष्मीकान्तं कमपि तरुणं रध्यया निष्पदन्तं रागाद्द्रष्टुं त्वरितमनसां राजधानीवधूनां प्रत्यादेशं भजति मधुरैः पादुके सिञ्चितैस्ते चेदोहारी कुसुमधनुषसिञ्चिनी मञ्जुनादः रङ्गाधीशे सह कमलया सादरं यायजूकैः सारं दिव्यं सवनहविषां भोक्तुमाहूयमाने नेदीयोभिर्निगमवजसां नित्यमंहप्रदीपैः प्रत्यालापं दिशति भवती पादुके सिञ्चितैस्वैः उपजाति उपास्य नूनं मणिपादुके त्वां रङ्गेशपादाम्बुजराजहंसीं पत्युः प्रजानामलभन्तपूर्वं मञ्जुस्वनं वाहनराजहंसाः अनादिमाया रजनीवशेन प्रस्वाभभाजां प्रतिबोधनार्हां पश्यामि नित्योदितवासरस्य प्रभादनान्दीमिव पादुके त्वां शृणोतु रङ्गाधिपतिः प्रजानामार्तध्वनिं क्वापि समुज्जिहानम् इतीव मत्वा मणिपादुके त्वं मन्दप्रचारैर्मृदुसिञ्चितासि
अन्ते ममार्तिं शमयिष्यतस्तामग्रे सरण्या पततो मुरारेः श्रमोपपन्नशृणुयां भवत्याः शीतानि पादावनि सिञ्चितानि स्वादूनि रङ्गेश्वरपादरक्षे श्रोत्रैः पिबन्धस्तव सिञ्चितानि भजन्त्यविद्योपचितान् शेषानन्तर्गतानात्मविधः कषायान् श्लोक 31 अवैमिरङ्गाधिपदे सकाशादवेक्षमाणेषु जनेषु रक्षाम् उदारनादां मणिपादुके त्वामोमित्यनुज्ञाक्षरमुद्गिरन्तीम् मधुद्विषस्वैरविहारहेदुर्मञ्जुस्वनान् शिक्षयसीव मातः पर्यन्तभाजोर्मणिपादरक्षे पद्माधरण्योर्मणिनूपुराणि वसन्ततिलकम् प्रास्थानिकेषु समयेषु समागतेषु प्राप्तापदं परिचितं द्विजपुङ्गवेन पुष्णाशिरङ्गनृपतेर्मणिपादुके त्वं पुण्याः घोषमिव गर्भमणिप्रणादैः आर्तध्वने रुचितमुत्तरमन्दकाले कर्णेषु मञ्जुनिनदेन करिष्यसीति वासं भजन्ति कृतिनो मणिपादरक्षे पुण्येषु देवि पुलिनेषु मरुद्वृधायाः स्तूत्ये बलेर्विमधने शकटस्य भङ्गे यात्रोत्सवेषु च विभोः प्रतिपन्नसख्या वीरायितानि बिरुदोपहितानि नूनं मञ्जुस्वनैः प्रथयसे मणिपादुके त्वं स्तोतुं प्रवृत्तमपि मां निगमस्तुतां त्वां व्यासज्यमानकरणं विषयेष्वजस्रम् अन्तर्मणिध्वनिभिरच्युतपादुके त्वं सम्बोधयस्यनुकलं सहजानुकम्पा देवस्य दानवरिपोर्मणिपादरक्षे प्रस्थानमङ्गलविधौ प्रतिपन्ननादाम् मा भैष्टसाधव इति स्वयमालपन्तीं जाने जगत्हृदयरक्षणदीक्षितां त्वां स्वच्छन्दविभ्रमगदौ मणिपादुके त्वं पादारविन्दमधिगम्य परस्य पुंसः चादस्वना प्रतिपदं जपसीव सूक्तं विद्रावणं किमपि वैरिवरूधिनीनां रक्षार्थमाश्रितजनस्य समुज्जिहाने रङ्गेश्वरे शरदिशेषभुजङ्गतल्पाद नादास्तव श्रुतिसुखा मणिपादरक्षे प्रस्थानशङ्खनिनदात् प्रथमे भवन्ति नित्यं पदाम्बुरुहयोरिह गोपिकां त्वां गोपी जनप्रियतमो मणिपादरक्षे सम्बन्नघोषविभवां गतिभिर्निजाभिः प्रीत्यैव न त्यजति रङ्गसमाश्रितोऽपि श्लोक 41 प्रायः पदावनि विभोः प्रणतार्तिहन्तुः प्रस्थानमङ्गलविधौ प्रथमोद्यतानि त्वच्चिञ्चितानि सपदि स्वयमारभन्ते कालोचितान् कनककाहलशङ्खनादान् आम्रेडितश्रुतिगणैर्निनदैर्मणीनामाम्नाय वेद्यमनुभावमभं गुरं ते उद्गास्यतां नियतमिच्छसि सामगानां तानप्रदानमिव शौरिपदावनि त्वम्
रथ्यासुरङ्गनृपतेर्मणिपादरक्षे त्वद्गर्भरत्नजनितो मधुरप्रणादः सन्दर्शनोत्सुकधियां पुरसुन्दरीणां सम्पद्यते श्रवणमोहनं मन्त्रकोशः आकस्मिकेषु समयेष्वपवार्यभृत्यानन्दःपुरं विशदि रङ्गपदौ सलीलं व्यामोहनेन भवती सुदृशामधीदे मञ्जुस्वनेन मदनोपनिषद्रहस्यम् यात्राविहारसमयेषु समुद्धितं ते रङ्गाधिपस्य चरणावनिमञ्जुनादं पर्याकुलेन्द्रियमृगग्रहणाय पुंसां सम्मोहनं शबरगीतमिव प्रदीमः प्रायेण सह्यदुःखितर्नदराजकन्या जामादुरागमनसूचनमीहमाना मञ्जुप्रणादसुभगैर्मणिपादुके त्वामन्तर्युतामहृदयौदकरत्नखण्डैः नित्यं विहारसमये निगमानुयादैर्विक्षेपताण्डविदगर्भमणिप्रसूतैः नादैः स्वयं नरकमर्दनपादरक्षे नादावसाननिलयं वदसीवनाथं साधारणेषु युवयोर्मणिपादरक्षे देवस्य दानवरिपोस्त्रिषु विक्रमेषु अद्यापि सिञ्चिदमिषादनुवर्तमानं न्यूनाधिकत्वविषयं कलहं प्रदीमः प्रायः पदावनि विभोः प्रणयापराधे मानग्रहं शमयितुं महिषी जनानाम् उच्चारयन्ति निनदैस्तव गर्भरत्नान्युद्धादमक्षरमुपाश्रय भारतीनाम् अन्तश्चरेषु पवनेषु जितेष्वभिज्ञाः प्रत्यग्मुखीं परिणमय्य मनःप्रवृत्तिम् आस्वादयन्ति सरसं मणिपादरक्षे नादावसानसमये भवती निनादम्। श्लोक 51 दाक्षिण्यमत्र नियदं नियदा सुधास्मिन्नित्युद्गतो नियदमच्युतपादरक्षे प्रत्येकसंश्रितपदस्तु तये भवत्योः सङ्घर्षवाद इव मध्यमणिप्रणादः सञ्चारकेलिकलहायिदगर्भरत्ना सांसिद्धिकं सकलजन्तुषु सार्वभौमं रक्षार्थिनां प्रधयसीव पदावनित्वं रङ्गेश्वरस्य निरवग्रहमानृशंस्यम् प्राप्तुं परं पुरिशयं पुरुषं मुनीनामभ्यस्यदा मनुदिनं प्रणवं त्रिमात्रं श्रीरङ्गराजचरणावनि सिञ्चितं ते शङ्के समुन्नयनसामविशेषघोषम् नित्यं समाहितधियामुपदर्शयन्ती नागेशयं किमपि धाम निजोर्ध्वभागे हृत्कर्णिकामनुगदा मणिपादुके त्वं मञ्जुस्वना स्फुरसि वाग्भ्रमरी परेव मानेषु दानवरिपोर्मणिपादरक्षे त्वामाश्रितेषु निगमेष्ववधीरितेषु मञ्जुस्वनैर्वदसि मैवमितीव मादर्वेलां लिलङ्घयिषदो मनुजान्निरोद्धुम् क्रन्तत्सु कादरतया करणव्यपाये
रङ्गोपशल्यशयितेषु जनेष्वलक्ष्यम् आसीदसि त्वरितमस्खलितानुकम्पा मादेव मञ्जुनिनदा मणिपादुके त्वं भास्वत्सुवर्णवपुषां मणिपादरक्षे पद्मासहायपदपद्मविभूषणानां मञ्जीरसिञ्चितविकल्पितमञ्जुनादा मञ्जूषिकेव भवती निगमान्तवाचा रङ्गेशपादकमला त्वदधीनवृत्तेरन्येषु केषुचिदलक्ष्यमनन्यवेद्यम् आम्नाय गूढमबहिर्मणिभिः क्वणद्भिर्नेदीयसां प्रथयसीव निजानुभावम् कालोपपन्नकरणात्ययनिर्विचेष्टे जातश्रमे मयि जनार्दनपादरक्षे आश्वासनाय पुरतः प्रसरन्तु मादर्वार्ताहरास्तवरवा शमितार्तयो मे संरक्षणाय समये जगदां त्रयाणां यात्रासु रङ्गनृपतेरुपतस्तुषीषु सम्पत्स्यते श्रुतिसुखैर्मणिपादरक्षे मङ्गल्यसूक्तिरनघा तव मञ्जुनादैः। श्लोक 61 गर्भोपलैर्गमनवेगवशाद्विलोलैर्वाचालिदा मधुभिदो मणिपादुके त्वं प्रस्तौषिभाविदधियां पथि देवयाने प्रस्थानमङ्गलमृदङ्गविशेषकोशम् पर्यङ्गमाश्रितवदो मणिपादुके त्वं पादं विहाय परिकल्पितमौनमुद्रा श्रोतुं प्रभोरवसरं दिशसीव मादर्नाभिः सरोजशयितार्भगसामगीतिम् भोगाय देवि भवती मणिपादरक्षे पद्मासहायमधिरोप्य भुजङ्गतल्पे विश्वस्य गुप्तिमधिकृत्य विहारहीना वाचं यमा किमपि चिन्तयतीव कार्यम् नित्यप्रबोधसुभगे पुरुषे परस्मिन्निद्रामुपेयुषि तदेकविहारशीला मञ्जुस्वनं विजहदी मणिपादुके त्वं संवेशमिच्छसि परं चरणान्तिकस्था लास्यं विहाय किमपि स्थितमाश्रयन्ती रङ्गेश्वरेण सहिता मणिमण्डपेषु मञ्जुस्वनेषु विरतेष्वपि विश्वमेदन्मौनेन हन्त भवती मुखरीकरोति विस्मापितेव भवती मणिपादरक्षे वैरोचनेर्वितरणेन तथा विधेन ये तावतालमिति देवि गृहीतपादा नादं त्रिविक्रममवारयतेव नादैः सामानिरङ्गनृपतिः सरसं च गीतं लीलागदेषु विनिवारयति स्वतन्त्रः श्रोतुं तव श्रुतिसुखानि विशेषवेदी मञ्जूनि काञ्चनपदावनि सिञ्चितानि तत्तादृशीं प्रथयदा रुचिरां स्वरेखां वर्णाधिकेन मधुसूदनपादरक्षे पश्यन्ति चित्तनिकषे विनिवेश्य सन्तो मञ्जुस्वनेन तव नैगमिकं सुवर्णम्
मुग्धस्य हन्तभवतीं स्तुवदो ममैदान्याकर्ण्यनूनमयथा यथजल्पितानि युद्धं वदत्वमिति शिक्षयितुं प्रणादान्मञ्जून्नुदीरयसि माधवपादुके त्वम् आदौ सहस्रमिति यत्सहसा मयोक्तं तुष्टुषदा निरवधिं महिमार्णवं ते आम्रेड यस्यथ किमेदमृश्यमाणा मञ्जुस्वनेन मधुजिन्मणिपादुके त्वम्। श्लोक 71 मालिनी परिमितपरिबर्हं पादुके सञ्चरिष्णौ त्वयि विनिहितपादे लीलया रङ्गनाथे नियमयदि विपञ्चीं नित्यमेकान्तसेवी निशमयितुमुदारान्नारदस्ते निनादान् विहरति विशिखायां रङ्गनाथे सलीलं गमनवशविलोलैर्गर्भरत्नैः कोणन्त्याः मणिवलयनिनादैर्मञ्जुलैस्ते दिशन्ति प्रतिवचनमुदारं पादुके पौरनार्यः अनुकृतसवनीयस्तोत्रशस्त्रां निनादैरनुगतनिगमां त्वामास्तिदो रङ्गनाथः अनितरविबुधार्हं हव्यमास्वादयिष्यन् विशदि चरणरक्षे यज्ञवाडं द्विजानां चरणकमलमेतद्रङ्गनाथस्य नित्यं शरणमिति जनानां दर्शयन्ती यथावत् प्रतिपदमपि हृद्यं पादुके स्वादुभावादनुवदति परं ते नादमाम्नायपङ्क्तिः रहितभुजगतल्पे त्वत्सनाधे प्रजानां प्रतिभयशमनाय प्रस्थिते रङ्गनाथे प्रथममुदयमानः पादुके तूर्यघोषात् प्रतिफलति निनादः पाञ्चजन्ये त्वदीयः वकुलधरतनुस्त्वं संहितां ह्यामपश्य श्रुतिपरिषदि तस्याः सौरभं योजयन्ति हरिचरणसरोजामोदसम्मोदितायाः प्रतिपदरमणीयाः पादुके ते निनादाः धनुतनयनिहन्तुर्जैत्रयात्रानुकूले शरदुपगमकाले साह्यजामापदन्ति श्रुतिमधुरमुदारं शिक्षितुं ते निनादं परिहृतनिजवासाः पादुके राजहंसाः विहरणसमयेषु प्रत्यहं रङ्गभर्तुश्चरणनखमयूखैः सोत्तरीया विशुद्धैः परिणमयसि नादं पादुके गर्भरत्नैर्दमयितुमिव शिष्यान् तीर्थिकाराजहंसान् परिषदि विरतायां पादुके रङ्गभर्तुः परिजनमपवार्य प्रस्थितस्यावरोधान् मणिनिकरसमुद्यन्मञ्जुनादापदेशादभिलपसि यथार्हं नूनमालोकशब्दम् गुरुजननियदं तद्गोपिकानां सहस्रं दिनकरतनयाया सैकते दिव्यगोपः वशमनयदयत्नाद्वंशनादानुयादैस्तव खलु पदरक्षे तादृशैर्मञ्जुनादैः
निजपदविनिवेशान् निर्विशेषप्रचारान् परिणमयति भक्तान् रङ्गनाथो यथा माम् इति विहरणकाले मञ्जुषिञ्जाविशेषैर्हितमुपदिशसीव प्राणिनां पादुके त्वम् अयमयमिति तैस्तैः कल्पितानन्वभेदान् प्रतिपदमवलोक्य प्राणिनां व्याकुलानां चडुलमणिकलापैः शौरिपादावनित्वं मुखरयसि विहारैर्मुक्तिखण्डापथाग्र्यम् पदकमलमुदारं दर्शयन्ती मुरारे कलमधुरनिनादा गर्भरत्नैर्विलोलैः विषमविषयतृष्णाव्याकुलानि प्रजानामभिमुखयसि नूनं पादुके मानसानि मधुरिपुपदरक्षे मन्दबुद्धौ मयि त्वामनवधिमहिमानं त्वत्प्रसादास्तुवाने मणिनिकरसमुद्धैर्मञ्जुनाथैः कवीनामुपरमयसि तांस्तान्नूनमुत्सेकवादान् शरणमुपगदे त्वां शार्ङ्गिणः पादरक्षे सकृदिति विधिसिद्धं त्यक्तुकामे विमोहाद प्रचलितमणिजालव्यञ्चितैः सिञ्चितैः स्वैरलमलमिति नूनं वारयस्यादरेण विकलकरणवृत्तौ विह्वलाङ्गे विलक्षं विलपति मयि मोहाद् बिभ्रती शौरिपादं परिसरमधिगन्तुं पश्य पादावनित्वं प्रतिभयमखिलं मे भर्सयन्ती निनादैः करणविगमकाले कालहुङ्कारशङ्गीत् द्रुतपदमुपगच्छन् दत्तहस्तः प्रियाभ्यां परिणमयदु कर्णे रङ्गनाथस्वयं नः प्रणवमिव भवत्याः पादुके मञ्जुनादम् कमलवनसखीं तां कौमुदीमुद्वहन्तं सविधमुपनयन्ती तादृशं रङ्गचन्द्रं प्रलयदिनसमुद्धान् पादुके मामकीनान् प्रशमय परितापान् शीतलैः सिञ्चितैः स्वैः प्रशमयदु भयं नः पश्चिमश्वासकाले रहसि विहरणं ते रङ्गनाथेन सार्धं नियतमनुविधत्ते पादुके यन्निनादो निखिलभुवनरक्षाघोषणाघोषलीलाम् त्रिकविनिहितहस्तं चिन्तयित्वा कृतान्तं गतवति हृदि मोहं गच्छदा जीवितेन परिकलयतु बोधं पादुके सिञ्चितं ते त्वरयितुमिव सज्जं त्वद्विधेयं मुकुन्दम् श्लोक 471 शिखरिणी उपघ्नं संवित्तेरुपनिषदुपोद्धातवचनं तव श्रावं श्रावं श्रुतिसुभगमन्दर्मणिरवं विजृम्भन्ते नूनं मधुमथनपादावनिममद्रवीभूतद्राक्षा मधुरिमधुरीणाफणितयः विलासैः क्रीणन्तो निखिलजनचेतांसि विविधा विहारास्ते रङ्गक्षितिरमणपादावनिमुहुः विगाहन्तामन्तर्मम विलुठदन्तर्मणिशिला कलात्कारव्याजक्षरदमृतधारादमनयः
श्रुतिश्रेणीस्ते यश्रुतिसुभगशिञ्चामुखरितां भजेम त्वां पद्मा रमणचरणत्रायिणि परं न मुद्रा निद्रा न द्रविणकणविश्राण न दशा विशालाहङ्कारं कमपि खनहुङ्कारपरुषम् तवैतच्छ्रीरङ्गक्षितिपदिपदत्रायिणि नृणां भवत्यागश्चिन्तारणरणगभङ्गाय शरीरे स्वं भावं प्रथयति यदा कर्णनवशाह्ननकर्णे भावी यममहिषखण्डाखणखणः परित्रस्ताः पुण्यद्रवपदनवेगात् प्रथमतः क्षरद्भिः श्रीरङ्गक्षितिरमणपादावनितदा विदामासुर्देवा बलिमदनसंरम्भमनखैः प्रणादैस्ते सद्यः पदकमलविक्रान्तिपिशुनैः शार्दूलविक्रीडितम् स्वेषु स्वेषु पदेषु किं नियमयस्यष्टौ दिशामीश्वरान् स्वैरालापकथाः प्रवर्तयसि किं त्रय्या सखासीनया रङ्गेशस्य समस्तलोकमहितं प्राप्ता पदाम्भोरुहं मा भैषीरिति मामुदीरयसि वा मञ्जुस्वनैः पादुके रङ्गे देविरथाङ्गपाणिचरणस्वच्छन्दलीला सखिस्थोगस्पन्दितरम्यविभ्रमगतिप्रस्तावकं तावकं कालोपागतकालकिङ्करचमूहुङ्कारपारम्परी दुर्वारप्रतिवावदूकमनकम् श्रोष्यामि सिञ्चारवम् त्वच्छिञ्चारवशर्करारससदा स्वादा सदा मुन्मदा माधर्माधवपादुके बहुविधा प्रायश्रुतिर्मुह्यति सारासारसकृद्विमर्शनपरिम्लानाक्षरग्रन्थिभिर्ग्रन्थैस्त्वामिह वर्णयाम्यहमदस्त्रासत्रपावर्जितः पृथ्वी तवाम्बकिलकेलदाङ्गदिवशेन गर्भाश्मनां रमारमणपादुके किमपि मञ्जुभिः सिञ्चितैः पदस्तुतिविधायिभिस्त्वदनु भावसिद्धान्तिभिः सयुध्यकलहायितं श्रुतिशतं समापद्यते गीति क्षिपदिमणिपादरक्षे नादैर्नूनं समाश्रितत्राणे रङ्गेश्वरस्य भवती रक्षापेक्षा प्रदीक्षणविलम्बम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे नादपद्धतिश्चतुर्दशी।